श्रीचन्दनं समर्पयामि ॐ गन्धद्वारा दुराधर्षां नित्यपुष्टां करीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् हरिद्राचूर्णं समर्पयामि कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ हृषीकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अधोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ श्रियै नमः ॐ विष्णवे नमः ॐ कमलायै नमः ॐ शार्ङ्गिणे नमः ॐ लक्ष्मी नमः ॐ वैकुण्ठनायकाय नमः ॐ इन्दिरायै नमः ॐ पुण्डरीकाक्षाय नमः ॐ रमायै नमः ॐ गरुडवाहनाय नमः ॐ भार्गव्यै नमः ॐ शेषपर्यङ्काय नमः ॐ विशालाक्षी नमः ॐ जनार्दनाय नमः ॐ स्वर्णाङ्गी नमः ॐ वरदाय नमः ॐ देव्यै नमः ॐ हरये नमः ॐ इन्दुमुख्यै नमः ॐ प्रभवे नमः ॐ सुन्दर्यै नमः ॐ नरकध्वंसिने नमः ॐ लोकमात्रे नमः ॐ महातपसे नमः ॐ भक्तप्रियायै नमः ॐ दानवारये नमः ॐ अम्बिकायै नमः ॐ मधुसूदनाय नमः ॐ वैष्णव्यै नमः ॐ देवकीपुत्राय नमः ॐ रुक्मिण्यै नमः ॐ केशिमर्दनाय नमः ॐ वरलक्ष्मी नमः ॐ जगन्नाथाय नमः ॐ कीरवाण्यै नमः ॐ हलायुधाय नमः ॐ नित्यायै नमः ॐ सत्यव्रताय नमः ॐ गौर्यै नमः ॐ सौरये नमः ॐ कान्तायै नमः ॐ सुरेश्वराय नमः ॐ नारायण्यै नमः ॐ हृषीकेशाय नमः ॐ पद्महस्तायै नमः ॐ त्रिविक्रमाय नमः ॐ माधव्यै नमः ॐ पद्मनाभाय नमः ॐ स्वर्णवर्णायै नमः ॐ निरीश्वराय नमः ॐ सत्यै नमः ॐ पीताम्बराय नमः ॐ शान्तायै नमः ॐ वनमालिने नमः ॐ क्षमायै नमः ॐ अनघायै नमः ॐ जयप्रदायै नमः ॐ बलिध्वंसिने नमः ॐ वसुधायै नमः ॐ पुरुषोत्तमाय नमः ॐ राज्यप्रदायै नमः ॐ अखिलाधाराय नमः ॐ मायायै नमः ॐ कंसविदारणाय नमः ॐ महेश्वर्यै नमः ॐ महादेवाय नमः ॐ परमायै नमः ॐ पुण्यविग्रहाय नमः ॐ रमायै नमः ॐ मुकुन्दाय नमः ॐ सुमुख्यै नमः ॐ मुचुकुन्दवरप्रदाय नमः ॐ वेदवेद्यायै नमः ॐ अब्धिजामात्रे नमः ॐ स्वरूपायै नमः ॐ अर्केन्दुलोचनाय नमः ॐ पुण्याङ्गनायै नमः ॐ पुण्यपादाय नमः ॐ पावन्यै नमः ॐ पुण्यकीर्तनाय नमः ॐ विश्वप्रियायै नमः ॐ विश्वनाथाय नमः ॐ वाग्रूपिणे नमः ॐ वासवानुजाय नमः ॐ सरस्वत्यै नमः ॐ स्वर्णगर्भाय नमः ॐ गायत्र्यै नमः ॐ गोपिकाप्रियाय नमः ॐ यज्ञरूपायै नमः ॐ यज्ञभोक्त्रे नमः ॐ भक्ताभीष्टप्रदायै नमः ॐ गुरवे नमः ॐ स्तोताप्रियायै नमः ॐ स्तोत्रकाराय नमः ॐ सुकुमार्यै नमः ॐ सुपर्णगाय नमः ॐ मानिन्यै नमः ॐ मन्दरधराय नमः ॐ सावित्र्यै नमः ॐ जन्मवर्जिताय नमः
ఓం మంత్రగోప్త్ర్యై నమః ఓం మహేశ్వాసాయ నమః ఓం యోగిన్యై నమః ఓం యోగివల్లభాయ నమః ఓం జయప్రదాయై నమః ఓం జయకరాయ నమః ఓం రక్షిత్రే నమః ఓం సర్వరక్షకాయ నమః ఓం శ్రీమహాలక్ష్మీ నమః ఓం శ్రీదేవ్యై నమః ఓం శ్రీభూదేవ్యై నమః ఓం శ్రీనీలాదేవ్యై నమః ఓం శ్రీగోదాదేవ్యై నమః ఓం శ్రీ అనంతాయ నమః ఓం శ్రీగరుడాయ నమః ఓం శ్రీమతే విశ్వక్సేనాయ నమః ఓం శ్రీ పరాంకుశాయ నమః ఓం శ్రీమతే రామానుజాయ నమః ఓం శ్రీమద్వరవరమునయే నమః ఓం స్వాచార్యేభ్యో నమః ఓం పూర్వాచార్యేభ్యో నమః ఓం సమస్త పరివారాయ సర్వదివ్యమంగళ విగ్రహాయ శ్రీమతే నారాయణాయ నమః ఓం శ్రీలక్ష్మీనారాయణ స్వరూపాభ్యాం భవ్య దంపతీభ్యాం నమః ధూపమాఘ్రాపయామి ఓం మూర్ధానందివో రతిం పృథివ్యా వై ఈశ్వానరమృతాయ జాతమగ్నిం కవిగం సంరాజమతిథింజనానామాసన్నాపాత్రం జనయంత దేవాః దీపం సందర్శయామి ఓం ఉద్దీప్యస్వ జాతవేదోపఘ్నన్నిరతిం మమ పశోగస్య మహ్యమావహ జీవనం చ దిశో దశ సంరాజం చ విరాజం చాభిశ్రేయాచనో గృహే లక్ష్మీరాష్ట్రస్య యా ముఖే తయా మాసగం సృజామసి ఓం మానో హ్యగుంసేజ్జాతవేదో గామస్వం పురుషం జగత్ అభిభ్రదగ్న ఆగహి శ్రియా మా పరిపాలయ ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం ఆవహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయం గామస్వం పురుషాణః అశ్వపూర్వాం రథమధ్యాం హస్తినాద ప్రబోధినీం శ్రియం దేవీముపక్వయే శ్రీర్మా దేవీ దుషతాం కాంసోస్మితాం హిరణ్యప్రాకారామార్ద్రాం జ్వలంతీం దృప్తా తర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం తామిహోపక్వయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతీం శ్రియం లోకే దేవముదారాం తాం పద్మనేమీం శరణమహం ప్రపద్యే లక్ష్మీర్మే నశ్యతాం త్వాం వృణే ఆదిత్యవర్ణే తపసోధిజాతో వనస్పతిస్తవ వృక్షోధ బిల్వః తస్య ఫలాని తపసానుదంతు మాయాంతరాయాశ్చ బాహ్యా లక్ష్మీః ఉపైతు మాం దేవ సఖః కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోऽస్మి రాష్ట్రేऽస్మిన్ కీర్తివృద్ధిం దదాతు మే క్షుత్పిపాసామలాం జ్యేష్ఠామలక్ష్మీం నాశయామ్యహం అభూతిమసమృద్ధిం చ సర్వాం నిర్ణుద మే గృహాత్ గంధద్వారాందురాధర్షాం నిత్యపుష్టాం కరేషిణీం ఈశ్వరీం సర్వభూతానాం తామిహోపక్వయే శ్రియం మనసః కామమాకూతిం వాచः సత్యమసీమహి పశూనాం రూపమన్నస్య మయి శ్రీశ్రయతాం యశః కర్దమేన ప్రజా భూతా మయి సంభవ కర్దమా శ్రియం వాసయ మే కులే మాతరం పద్మమాలినీం ఆపస్రజంతు స్నిగ్ధాయ చిక్లీతవ సమే గృహే నిజ దేవీం మాతరం శ్రియం వాసయ మే కులే ఆర్ద్రాం పుష్కరిణీం పుష్టిం సువర్ణాం హేమమాలినీం
सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः आर्द्राम् यः करिणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः मआवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्वान् पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् ॐ महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीला प्रचोदयात् वन्दे पद्मकराम् प्रसन्नवदनाम् सौभाग्यदाम् भाग्यदाम् हस्ताभ्यामभयप्रदाम् मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्ताम् सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराम् सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् प्रकृतिम् विकृतिम् विद्याम् सर्वभूतहितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिकाम् वाचम् पद्मालयाम् पद्माम् शुचिम् स्वाहाम् स्वधाम् सुधाम् धन्याम् हिरण्मयीम् लक्ष्मीम् नित्यपुष्टाम् विभावरीम् अदितिम् च दितिम् दीप्ताम् वसुधाम् वसुधारिणीम् नमामि कमलाङ्कान्ताम् क्षमाम् क्षीरोदसम्भवाम् अनुग्रहपराम् वृद्धिम् अनघाम् हरिवल्लभाम् अशोकामृताम् दीप्ताम् लोकशोकविनाशिनीम् नमामि धर्मनिलयाम् करुणाम् लोकमातरम् पद्मप्रियाम् पद्महस्ताम् पद्माक्षीम् पद्मसुन्दरीम् पद्मोद्भवाम् पद्ममुखीम् पद्मनाभप्रियाम् रमाम् पद्मबालाधराम् देवीम् पद्मिनीम् पद्मगन्धिनीम् पुण्यगन्धाम् सुप्रसन्नाम् प्रसादाभिमुखीम् प्रभाम् नमामि चन्द्रवदनाम् चन्द्राम् चन्द्रसहोदरीम् चतुर्भुजाम् चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीम् पुष्टिम् शिवाम् शिवकरीम् सतीम् विमलाम् विश्वजननीम् तुष्टिम् दारिद्र्यनाशिनीम् प्रीतिपुष्करिणीम् शान्ताम् शुक्लमाल्याम् वराम् श्रियम् भास्करीम् बिल्वनिलयाम् वरारोहाम् यशस्विनीम्
वसुन्धरामुदाराङ्गाम् हरिणीम् हेममालिनीम् धनधान्यकरीम् सिद्धिम् स्त्रैण सौम्याम् शुभप्रदाम् नृपवेश्मगतानन्दाम् वरलक्ष्मीम् वसुप्रदाम् शुभाम् हिरण्यप्राकाराम् समुद्रतनयाम् जयाम् नमामि मङ्गलाम् देवीम् विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीम् देवीम् सर्वोपद्रववारिणीम् नवदुर्गाम् महाकालीम् ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलभासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीप्रसीदशरणम् शरण्ये। जय श्रीमन्नारायण।